शान्ताद्योः शान्ता पृथिवी शान्तमिदमुर्वन्तरिक्षं शान्ता उदन्वतीरापः शान्ता नः सन्तोषधीः ॐ शान्तानि पूर्वरूपाणि शान्तं नस्तु कृताकृतं शान्तं भूतं च भव्यं च सर्वमेव शमस्तु नः ॐ इयं या परमेष्ठिनी वाग्देवी ब्रह्म संश्रिता ययैव सस्रुते घोरं तयैव शान्तिरस्तु नः ॐ इयं यत्परमेष्ठिनं मनो वां ब्रह्म संश्रितं येनैव सस्रुते घोरं तेनैव शान्तिरस्तु नः ॐ इमानि यानि पञ्चेन्द्रियाणि मनः षष्ठानि मे हृदि ब्रह्मणा संशितानि यैरेव सस्रुते घोरं तैरेव शान्तिरस्तु नः ॐ शन्नो मित्रः शं वरुणः शं विष्णुः शं प्रजापतिः शन्न इन्द्रो बृहस्पति शन्नो भवत्वर्यमा स्वाहा ॐ शन्नो मित्रः शं वरुणः शं विभस्वान् समन्तकः उत्पाताः पार्थिवान्तरिक्षाः शन्नो दिवितराग्रहाः ॐ शन्नो भूमिर्वेप्यमाना शमुल्कानिर्हतं च यत् शङ्गावो नो हि दक्षिणा शम्भूमिरवतीर्यतीः ॐ नक्षत्रमुल्काभिहतं शमस्तु नः शन्नो भिताराः शमुसन्तु कृत्याः शन्नो निघाता भल्गाः शमुल्का देशोपसर्गाः